గోవింద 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 గోవింద. ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्. पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा. चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रियै जातश्रिय अनिर्जाय श्रियं वयोजरितृभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भवन्ति सत्यस्समिधा मिथद्योने श्रिय एवैनं तच्छ्रिया मा दधाति सन्ततमृचा वषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा परो वपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वद्दीपयामसि यत्ते मन्युपराप्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणाम् श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी
प्रसोदरी सदने सत्याजने सीता समुद्रवती सावित्री हना देवी मह्यगी महधरणी महर्व्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिदिहा वायुमती जलसजनी श्रियं धाराजा सत्यन्धो परिमेदिनी स्वपरिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मी प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपसृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतीचिमेनागं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्ष तच्छ्रोणैति श्रव इच्छमाना पुण्यग्श्लोकं यजमानाय कृण्वति कृणाहि श्रुतवती सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु ध्रुवा दिशां विष्णुपत्न्यघोरास्येषा नासहसो यामनोता बृहस्पतिर्मातरिष्वतवायुः सन्धुवानावाता अभिनो गृह्णन्तु विष्टम्भ दिवाधरुणपृथिव्या अस्येषा जगतो विष्णुपत्नी तन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश ऋतमवादिश सत्यमवादिश तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाजेया चोदिताय चानुदिताय
तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृत मन्त्रपतय परादुर्माहमृषीन् मन्त्रकृत मन्त्रपतीन् परादा वैश्वदेवीम् वाचमुद्यासकं शिवामदस्ता जुष्टां देवेभ्यः शर्म मेद्यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमध्यासकं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः गच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषज शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वातः पवताम् मातरिश्वासन्नस्तवतु सूर्यः सम्भवन्तु नः सकोरात्रे प्रतिधीयता समुषानो यच्छतु समादित्य उदेतु नः शिवानश्यन्तमा भव सुमृडीका सरस्वती माते व्योमसन्दृशे स्वशिवास्तु मध्वास्तु मन्त्रभूयास्ममावास्तच्छक्ष्मक्यवास्तु भूयात् योऽस्मान् द्वेष्टियं च वयं द्वेष्मः प्रतिष्ठासे प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाश्छेत्स्मक्य प्रतिष्ठः स भूयात् योऽस्मान् द्वेष्टियं च वयं द्वेष्मः आवातवाहि भेषजं विवातवाहि यत्रपः त्वगं हि विश्वभेषज देवानां दूत ईयसे वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्
न्यवातु यद्रपः यदतो वातते गृहे मृतस्य निधिर्हितः ततो ततो न देहि जीवसे ततो न देहि भेषज न मह आवह वात आवातु भेषजम् सम्भर्मय भर्न हृदय प्रणआयोगंशितारिषते इन्द्रस्य गृहसितं त्वा प्रपद्ये सगुस्सा स्वः सहयन्मे अस्ति तेन प्रपद्ये भुव प्रपद्ये सुव प्रपद्ये भोर्भुवः सुव प्रपद्ये वायं प्रपद्येनार्ता देवतां प्रपद्ये स्मनमाखणं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वताश्च ययावातस्वस्त्या स्वस्ति मान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्योर्मापातं प्राणापानो मामाहाशिष्टं मयि मेधाम् मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधाम् मयि प्रजां मयि सूर्यो भ्राजो दधातु द्युभिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रवरुणो मामहन्तामदितिः सिन्धुपृथिवी उत द्यौः कयानश्चित्र आभुवदूती सदा वृधा सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानां मगं हेष्ठो मत्सदन्धसः दृढाचिदारुजेवसो अभीषुनः सखीनामविता चरितॄणाम् शतं भवास्योतिभिः वयस्सुपर्णा उपसेदुरिन्द्रं प्रियमेधा ऋषयो नाधमानाः अपध्वान्तमोर्नुहि मूर्धिजक्षर्ममध्यस्मान् निधयेव बद्धान् शन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु धर्मित्रास्तस्मै भूयासर्योऽस्मान् द्वेष्टियं च वयं द्वेष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे
दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथा आपो जनयथाचनः पृथिवी शान्ता साक्तिना शान्ता सा मे शान्ता शुचगं समयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं समयतो यौ शान्ता सादित्येन शान्ता सा मे शान्ता शुचगं समयतो पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगं शान्त्या सर्वशान्त्या मह्यन्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः येह श्रीश्च क्रीश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि तिष्ठन्तमनो तिष्ठन्तु मामगश्रीश्च ह्रीश्च धृतिश्च तपोमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषो दोषधीनागुं रसेनोत्पर्जन्यस्य शुष्मेनोदस्थाममृतागुम् अनो तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतकं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीता श्याम शरदः शतं च सूर्यम् दृशे य उदगान्महतोर्नवाद्विभ्राजमानः सलिलस्य मध्यात् समावृषभलोहिताक्षसूर्य विपश्चिन्मनसा पुनातो ब्रह्मणश्चैतन्यसि ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा मही धारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवीगं
सदेवान् यदहं वेद तदहं धारयामि मामद्वेदोऽधिविश्रसते मेधामनीषे मा विशतागं समीची भूतस्य भव्यस्यावरुद्धै सर्वमायुरयानि आभिर्गीर्भिर्यदत नमो नमः आप्यायय हरिवो वर्धमानः यदा स्तोत्रेभ्यो महिगोत्रारुजासि भूयिष्ठभाजो अधते स्यामा ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः शिक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्तानः इत्युक्तशिक्षा ध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथ दस्संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिप्रजमध्यात्मा तामहासंहिता इत्याचक्षते अथाधिलोकम् पृथिवीपूर्वरूपम् यरत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यधिलोकम् अथाधिज्योतिष अग्निपूर्वरूपम् आदित्यवत्तररूपम् आपसन्धिः वैद्युतसन्धानम् इत्यधिज्योतिष अथाधिविद्यम् आचार्यपूर्वरूपम् अन्तेवास्योत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धानम् इत्यधिविद्यम् अथाधिप्रज मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् इत्यधिप्रजम् अथाध्यात्मा अधराहणपूर्वरूपम् उत्तराहणरत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मा इति मामहासंहिताः यजेवमेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसामृषभो विश्वरूपः छन्दोभ्योऽध्यभृतात्सं बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारण भूयासम् शरीरं मे विचर्षण जिह्वा मे मधुमत्तमा
भ्यां भोरिविश्रव ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना सर्वाणाचिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह सोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा त्वा भगप्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहन्त्वजिवृजे स्वाहा यथा प्रवतायन्ति यथा मासा अहज्जर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशासि प्रमाभाहे प्रमापद्य स्वाहा भूर्भुवस्सु वरिति वा एतास्तिस्रो व्याहृतयः आसामुहस्मै ताञ्चतुर्थी माहाचमस्यः प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भरति वा अयं लोकः भुव इत्यन्तरिक्षम् सवरित्यसौ लोकः मह इत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भव इति वायुः सुवरित्यादित्याः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भोरिति वार्चः भुव इति सामानि स्वरिति यजोगंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते तावायेताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः आयवेदा सवेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति तय एषो अन्तर्हृतय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्त
वर्तते व्यपह्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भव इति वायौ स्ववरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षन्द्यौर्दिशवान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप औषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्म प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् कर्ममागुंसक्स्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचते पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तेनैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनुकृतिः स्म वा आप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति ओमित्यध्वर्यप्रतिगरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तप नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने
ये वेति नाकमौद्गल्याः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिवा कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपितृवाजिनीव स्वमृतमस्मि द्रविणगं सवर्चस मेधा अमृतक्षिताः इति त्रिशङ्कर्वेदानुवचन वेदमनोच्चाचार्यन्ते वासिना मनुषास्ति सत्यं वद धर्मं चरा स्वाध्यायान्मा प्रमादः आचार्याय याय प्रियं धनमाहृत्य प्रजातन्त्रं माव्यवच्छेत्सीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भोज्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि न इतराणि यान्यस्माकं सुचरितानि तानि त्वया पास्यानि न इतराणि एके चास्मच्छ्रेयागंस ब्राह्मणाः येषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देय अश्रद्धया देयम् श्रिया देय ह्रिया देयम् भिया देय संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणास्तमर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु ये तत्र ब्राह्मणास्तमर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् सन्नो मित्रः संवरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश प्रथमवादिश सत्यमवादिश तन्मामा
आवीत तद्वक्तारमावीत आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करभावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोति परं तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् स अश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्मात् वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्निरापः अभ्यः पृथिवी पृथिव्या ओषधयः औषधेभ्योऽन्नम् अन्नात् पुरुषः एष पुरुषोन्नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते याः काश्च पृथिवीगश्रिताः अथो अन्नेनैव जीवन्ति अथैनदपियन्त्यन्ततः अन्नकं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नकं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते तान्यन्नेन वर्धन्ते अद्यते च भूतानि तस्मादन्नन्तदुच्यत इति तस्मात् वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्राण एव शिरः ज्ञानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः स वा
ఏష పురుష విధ ఏవ తస్య పురుష విధతా అన్వయం పురుష విధః తస్య యజురేవ శిరః దక్షిణ పక్షః కామోత్తర పక్షః ఆదేశ ఆత్మా అథర్వాంగిరద పుచ్చం ప్రతిష్ఠా తదప్యేష శ్లోకో భవతి యతో వాచో నివర్తంతే అప్రాప్య మనసా సహ ఆనందం బ్రహ్మణో విద్వాన్ న బిభేతి కదాచనేతి తస్యైష ఏవ శారీర ఆత్మా పూర్వస్య తస్మాన్మనోమయాత్ అన్యోంతర ఆత్మా విజ్ఞానమయః తేనైష పూర్ణః సమా ఏష పురుష విధ ఏవ తస్య పురుష విధతా అన్వయం పురుష విధః తస్య శ్రద్ధైవ శిరః దక్షిణ పక్షః సత్యముత్తర పక్షః యోగ ఆత్మా మహపుచ్చం ప్రతిష్ఠా తదప్యేష శ్లోకో శ్లోకో భవతి గంధము పూసే వేళ కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేళ కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా అద్దము చూచే వేళే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేళే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేళ కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేళ కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చినా సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చినా ఇవల జవులు నీకు నేలే వెంకటపతి
కమలము పూసే వేళ కమ్మని మీనా